विश्वरूपम् विरूपाक्षम् विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमोऽस्तु पुरुषो वै रुद्रः सन्महो नमो नमः विश्वम् भूतम् भुवनम् चित्रम् बहुधा जातम् जायमानम् च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमोऽस्तु तद्रुद्राय प्रचेतसे मेढुष्टमाय भोजेमसिन्दमगुम् हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमोऽस्तु यस्य वै गङ्गत्यग्निहोत्र हवणे भवति प्रत्येवास्याहुतयस्तिष्ठन्त्यथो प्रतिष्ठित्यै सहना भवतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै